त्वमिष्टमन्वशिव्यान्विकिं स्वाहा इदं अग्नयों जेते शतं वर्णं जेतहस्रं जज्ञापासावितामन्तते भिन्नध्यसविजविश्वमुञ्चन्तु मरुतुराय स्वाहा इदं वरुणायों सवित्रे विष्णं विश्वभ्यमरुद्रस्वर्गेभ्यं वरुणोपासमत्वं नवाधमं विमध्यमं तथायो तथा वै भवानागतुचितामत्वाहा इदं वरुणाय ओं प्रजापते स्वाहा इदं प्रजापते अग्निप्रजान्तां पूजाङ्कारी ओं गणपति हवामहे प्रियन्तां गणपति हवामहे निरन्तां श्रीपति वस्वं पदार्थं नमः पद्यर्घ्यगन्धपुष्पदुपरिवासनैवेद्यं समर्पयामि। सवित्रापस्तादिभ्य आपं नमः पादाश्रम नमः पाद्यर्घ्यगन्धपुष्पदुपरिवासनैवेद्यं पूजयो आब्रह्मण ब्रह्मणो ब्रह्मवर्चसि जायतं महाराष्ट्रराजन्यसुरोहितवादिमादयतं ब्रह्मप्रसाय आसं नमः पादाश्रम नमः पाद्यर्घ्य गन्धपुष्पदुपरिवासने नैवेद्यं समर्पयामि। ॐ अपृष्ठेन रस्तावर्तमाननिवेशेन मूर्तमर्चञ्च हिरण्येन सवितारचनादिपजातिगुणान्वादितनोग्निवासनं नमः पादासनं नमः पाद्यर्घ्यगन्धपुष्पोदुपरिवासनैवेद्यं समर्पयामि। ॐ गणनन्तां गणपतिं हवामहे प्रियानन्तां देवते हवामहे प्रियानन्तां देवते वस्त्रमूर्तगणपत्यादिपतिवताद्वैतपञ्चामृतनैवेद्यं स्वाहा। ॐ सावित्री गायत्री सरस्वती पञ्चामृतनैवेद्यं स्वाहा। ॐ ब्रह्मणे पञ्चामृतनैवेद्यं स्वाहा। ईश्वरदेवताय पञ्चामृतनैवेद्यं स्वाहा। नैवेद्यन्ते ओम नमो गणेश विघ्नेश गिरिजानन्दनं प्रभु मम विघ्ननिहत्याशो सर्वसिद्धिरुतो देवेन्द्रं गुणमन्दारं मकरन्दं गणारुण विघ्ननरं चरणाम्बुजे नमः। ममायुर्देह सोर्देहि श्रियं देहि त्वमेव च पुत्रं पुत्रं प्रपुत्रीं च देहि मे गणनायकं। ॐ सूर्यसमङ्गारप्रज्ञं दिवौदुवकिराभो केतुरेतु प्रयच्छन्तु मध्यमायुगुणग्रहः इन्द्राग्निजमनैरुतमनाधिपो शङ्करपदनित्यं त्वमं पातु सर्वदा। वरुणत्मपञ्चश्रीजलानाम् अधिकारिणी पूजयिष्याम्यहं भक्त्या सर्वकामार्थसिद्धे। स्थानेश्वरी नमस्तुभ्यं सर्वसुख्यप्रदायिनि स्थानकामप्रदे देवी सदा मङ्गलकारिणि। यस्यार्थे क्रियते पूजा तत्कार्यं सुफलं भव। अस्माकं गणपत्यात्मदेवताचरणं सावित्री त्वं वेदमातो ब्रह्मदेव समाचिता पूजा उत्सव विवाहेषु शुभं कुरु नमस्तुते। चतुर्मुखं तु वेदानां रुजदोषामदारिणि कंसवानसमायुक्तं तस्मै ब्रह्म नमस्तुते। करुणां वदनं निधि जगच्चक्षुदिवाकरं लोकनाथ सोमेत्वं सूर्यग्रह नमस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयगताहिन देवी दुर्गे देवी नमस्तुते। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ नवाते ॐ गणनन्तां गणपतिं हवामहे प्रियानन्तां त्रिपतिं हवामहे निधिनन्तां निधिपतिं हवामहे वसु मम स्वाहा। इदं गणेशाय आकृष्टेन स्वाहा आदित्याय तद्विष्णु परमपदं सदा पश्यन्ति सूर्यदिव्यचक्षुरात्मक स्वाहा। इदं विष्णुमे जगन्नाथाय त्र्यम्बकं जजामहे सुगन्धिपुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्युर्मुख्यमाप्ता स्वाहा। इदं ईश्वराय अम्बे अम्बिकां बालिके नमानितिकर्षण स्वसत्यं कपिलवासिनि स्वाहा। इदम् अम्बिकायै ॐ भूर्भुवस्सुः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो न प्रचोदयात् स्वाहा। इदं सावित्रिदिव्यै ॐ भूर्भुवस्सुः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो न प्रचोदयात् स्वाहा। इदं गायत्रिदिव्यै ॐ भूर्भुवस्सुः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो न प्रचोदयात् स्वाहा। इदं सरस्वतीदिव्यै ॐ आब्रह्मण ब्रह्मण ब्रह्मवर्चसि जायतं महाराष्ट्रराजन्यं सुरविश्वमिति महारथजायतं स्वाहा। इदं ब्रह्मणे ॐ छन्देभ्यो स्वाहा। इदं छन्देभ्यो ॐ देवेभ्यो स्वाहा। इदं देवेभ्यो ॐ ऋषिभ्यो स्वाहा। इदं ऋषिभ्यो ॐ श्रद्धायै स्वाहा। इदं श्रद्धायै ॐ मेधायै।